शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं विराजित शङ्खचक्र कौमोदकी सरसिजं करुणासमुद्रं राधा सहायमतिसुन्दर मन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमं दशकं भगवन्महिमानुवर्णनम् सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वम् तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम् एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावद्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वं यतत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति भूषः श्रूयते व्यासवाक्यम्। तत् तत् स्वच्छत्वात् यदच्चादित परसुखचिद्गर्भ निर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निलीनानेकमुक्तावलिसुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचः त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमजभजसे अजभजसे यत्क्रियामीक्षणाख्याम् तेनैवोदेति लीना प्रकृतिः असति कल्पापि कल्पादिकाले तस्या संक्षुब्धमंशं कमपि तम् अतिरोधायकं सत्त्वरूपम् सत्त्वं धृत्वा दधासि स्वमहिम विभवा कुण्ठवैकुण्ठरूपम् तत्ते प्रद्यग्रधाराधर ललितकला यावली केलिकारम् लावण्यैसैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मी निःशङ्कलीला निलयनम् अमृतस्यन्द सन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुतर भवखेदावः जीवभाजाम् इत्येवं पूर्वमालोचितम् अजितमया नैवम् अद्य अभिजाने नो चेत् जीवाः कथं वा मधुरतरमिदं तत्त्व तत्त्वपुश्चिद्रसार्द्रम् नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्भोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैः अभ्यर्थितानपि अर्थान् कामान् अजस्रं वितरति परमानन्दसान्द्राङ्गतिं च इत्थन्निशेषलभ्यः निरवधिकफलः पारिजातो हरे त्वम् क्षुध्रन्तं चक्रवाटिद्रुमम् अभिलषति व्यर्थम् अर्थिव्रजोऽयम् कारुण्यात् काममन्यन् ददति खलु परे स्वात्मदस्मौ विशेषात् ऐश्वर्यादीशतेने जगति परजने स्वात्मनोऽपीश्वरस्त्वम् त्वय्युच्चैरारमन्ति प्रतिमद प्रतिपदमधुरे चेतनास्फीतभाग्याः
तञ्चात्मा राम एवेति अतुलगुणगणाधार शौरे नमस्ते। ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजो हराणाम् तेजसंहारि वीर्यं विमलमपि यशः निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीः अखिलविदसि न क्वापि ते सङ्गवार्ता तद्वाता गारवासिन् मुरहर भगवच्छब्दमुख्याशयोऽसि। ओमिति श्रीमन्नारायणीये भगवन्महिमानवर्णनं नाम प्रथमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वितीयं दशकं भगवद्रूपवर्णनम्। सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमार्दहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत् कौस्तुभम् तद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे। केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्क सङ्गतगदा शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदा मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं तद्रूपमाश्चर्यतोपाश्चर्यं भुवने न कस्य कुतुकं पुष्णाति विष्णो विभो तत्ताद्रं मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्याः भगकष्टमच्युत विभो तद्रूपमानोज्ञक प्रेमस्थैर्यमयात् अचापलबलात् चापल्यवार्तोऽतभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेत्यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते एतद्ध एतद्ध्यानगुणान् कीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैवदयितप्रस्तावदत्तादरा एवं भूतमनोज्ञता तव सुधा निष्यन्दसन्दोहनम् तद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमूर्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानभय कर्मज्ञानमयात् भृशोत्तमतरः योगीश्वरे गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकाशात्मिका भक्तिर्निश्चममेव विश्वपुरुषैः लभ्या रमावल्लभ निष्कामं नित्यस्वधर्म निष्कामं नियतस्वधर्मचरणं यत्कर्म योगाभिधम् तद्दूरेत्यफलं यदोपनिषदज्ञो तद्दूरेत्यफलं यदोपनिषदज्ञानोपलभ्यं पुनः तत् तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो तत्प्रेमात्मक भक्तिरेव सततं स्वादीयसी श्रेयसी अत्यास अत्यायासकराणि कर्मपठलानि आचर्य निर्यन्मलाः बोधे भक्तिपथे थवापि उचितताम् आयान्ति किं तावता क्लिष्ट्वा तर्कपथे परन्तप वपुः ब्रह्माख्यमन्ये पुनः चित्ताद्रत्वं मृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः तद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे तत्पद प्रेम प्रौढि रसाद्रता धृततरं वातालयाधीश्वर। ओमिति श्रीमन्नारायणीये श्री भगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तम्।
नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अत तृतीयं दशकम्। भक्त प्रार्थना भक्त स्वरूप वर्णनं च भक्त प्रार्थना भक्त स्वरूप वर्णनं च पठन्तो नामानि प्रमथभरसिन्धो निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्ताः त्वयि खलु रमन्ते परममूढ अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवा रसभरेऽप्यनासक्तं चित्तम् भवति बत विष्णो कुरु दया भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहं गायं गायं कुहचन विवच्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृताम् मदीयक्लेशौघ प्रशमनदशा नाम कियती न के लोकेऽस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ताः मुक्ताः सुखगतिमसक्ताः विदधते मुनिप्रौढारूढाः जगति खलु गूढात्मगतयः भवत्पादाम्भोज स्मरण विरुजो नारदमुखाः चरन्ति शस्वैरं सतत परिनिर्भात परचित् सदानन्दाद्वैत प्रसर परिमग्नाः किमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशोघम् न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन्मिथ्यारथ्या पुरुषवचन प्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा तद्गुणरसात् किमप्यारूढा चेत् अखिल परिताप प्रशमनी पुनश्चान्ते स्वान्ते विमल परिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्राप्त्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसम् भवेत् क्षेत्रे भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथ ते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूताधिव्याधि प्रसभजनिते मामकहृदि तदीयं तद्रूपं परमसुखचिद्रूपमुद्यात् उदञ्चत्रोमाञ्चः गलितबुः हर्षाश्रुनिवहः यथा विस्मर्यासं दुर्पशमपीडा परिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूत् वरदगतभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां सदमन किमुक्तेर्भूयोभिः तव हि करुणा यावदुदयात् अहं तावद्देव प्रहितविविधात प्रलपितः पुरः क्लृप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्तिव्यक्तं नतिनुतिनिषेवाः विरचयन् ओमिति श्रीमन्नारायणीये भगवत्स्वरूपवर्णनं भक्ति प्रार्थना चेति तृतीयं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च कल्यतां मम कुरुष्व तावतीं कल्यते भवतुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढतादिभिर्यमैः आप्लवादिनियमैश्च पाविताः कुर्महे दृढममि सुखासनम् पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततम् प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृद् यास्महे भवतु पासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतः
धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसम् अन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरम् तद्वपुः सुचिरशीलनाभशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन् मधुरता हृतात्मनाम् सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयि तेव भासते तत्समास्मदनरूपिणीं स्थितिम् तत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परित्युचत परिच्युतौ आरभेमहि च धारणादिकम् इत्थमभ्यसन निर्भरोल्लस तत् त्वत्परात्मसुख कल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् तत्समाधिविजये तु यः पुनः मोक्षरसिकः क्रमेण वा योगवश्यमनिलम् षडाश्रयैः उन्नयत् यजः शनैः लिङ्गदेहमपि सन्त्यजन्नथः लीयते त्वयि निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः साधमेव करुणैर्निरीयते अग्निवासरवलक्षपक्षगैः उत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणाद्यते ईयते भवतु पाशयस्तदा वेधसः पदमतः पुरैव वा तत्र वा तव पदेऽथ वा वसन् प्राकृतप्रययेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य तस्य च क्षितिपयो महो महो निलद्यः महत्प्रकृतिसप्तकावृतीः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् ओमिति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च नाम चतुर्थं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चमं दशकं विराट् पुरुषोत्पत्तिप्रकारवर्णनम् व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक् व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राकृते प्रक्षये मायाता मायायां गुणसाम्यरुद्धि विकृतौ त्वय्यागतायां लयम् नो मृत्युश्च तदामृतं च समभूत् नान्हो न रात्रे स्थितिः तत्रैकस्त्वम् अशिष्यथाः किल परानन्दप्रकाशात्मना कालः कर्म गुणाश्च जीवनिवहाः विश्वं च कार्यं विभो चिल्लीलारतिं मेयुषि त्वयि तदा निर्लीनता माययुः तेषान्नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशा भूयो भवेत् सम्भवः एवं च द्विपराधकालविगतौ ईक्षां सुसृक्षात्मिकाम् बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु शक्ति मायातः मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुः तस्या सहायक्रियाम् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान्
भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् यो योऽसौ माया सा खलु बुद्धितत्त्वमसृजन् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि सः तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहत् तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधताम् आसाद्य वैकारिकः भूयस्तेजस तामसा विधि भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियम् देवानिन्द्रियमानिनो कृतदिशा वातार्कपाशेष्विनः वह्नीन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्र शारीरकान् भूमन्मानसबुद्ध्य भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्य वृत्त्यन्वितम् तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणः तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दात् व्योम ततः ससर्जित विभो स्वशन्ततो मारुतम् स्म तस्माद्रूप तस्माद्रूपमतो महोऽथ चरसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनाद् आद्याद्य धर्मान्वितं भूतग्राममिमौ भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामत तामसात् एते भूतगणाः ततेन्द्रियगणाः देवाश्च जाताः पृथक् नोषेकुर्भुवनाण्ड निर्मितविधौ देवैरमीभिस्तदा त्वं नानाविधशक्तिभिर्नुतगुणः तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः अण्डं तत्खलु पूर्वसृष्टसलिले अत्तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपं विराडाह्वयम् साहस्रैकरपादमूर्धनिवहैः निःशेष जीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् ओमिति श्रीमन्नारायणीये विराट् पुरुषोत्पत्ति प्रकार वर्णनं नाम पंचमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ षष्टमं दशकं विराड विराड्देहस्य जगतात् जगत्मत् जगतात्मत्ववर्णनं विराट्देहस्य जगतात्मत्ववर्णनम् एवं एवं चतुर्दश जगन्मयताङ्गतस्य पातालयमीश तव पादतलं वदन्ति पादोद्भदेशमपि देव रसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानो किञ्चोरुभागयुगलं वितलातले द्वे क्षोणीतलं च घनमम्बरमङ्कनाभिः वक्षश्च शक्रनिलयः तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्व सत्यम् एवं जगन्मयतनो जगताश्रितै एवं जगन्मयतनो जगता श्रुतैरपि अन्यैर्निबद्ध वपुषे भगवन्नमस्ते तद्ब्रह्मरन्ध्र मदमीश तद्ब्रह्मरन्ध्र पदमीश्वर विश्वकन्द छन्दांसि केशवघनास्तव केशपाशाः उल्लासि चिल्लयुगलं द्रुहिणस्य गेहम्
पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वियुगलम् तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्टौ तारागणाश्च दशनाशमनश्च दंष्ट्राः मायाविलासहसितं श्वसितं समीरः जिह्वा जलं वचनमेष शकुन्तपङ्क्तिः सिद्धातयस्वरगणाः मुख मुखरन्ध्रमग्निः देवाभुजास्तनयुगन् तव धर्मदेवः पृष्ठन् त्वधर्मैह देव मनः मनःसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये शेपः प्रजापतिरसौ वृषणौ च मित्रः शोणीस्थलं मृगगणाः पदयोर्नखास्ते अस्त्युष् अस्- हस्त्युष्ट्रसैन्धवमुखा गमनन्तु कालः विप्रादिवर्णभवनं वदनाब्जबाहो चारोरुयुग्मचरणं करुणाम्बुधे ते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणः अस्थिकुलानि शैलाः नाड्यः समुदयस्तरवश्चरोम जीयादिदं वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्मभाजां कर्मावसानसमये रमणीयमाहुः तस्यान्तरात्मा वपुषे विमलात्मने ते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् ओमिति श्रीमन्नारायणीये विराड्देहस्य जगतात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तमं दशकम् हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठ दर्शनं च एवं देव चतुर्दशात्मक जग एवं देव चतुर्दशात्मक जगद्रूपेण एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योर्ध्वं खलु यत् सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकम् यो भूत्स्फीतरजो विकार विकसन् नाना शुश्रूषारसः सोऽयं विश्वनिसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं कल्पनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत् जगतां पते तपतपेत् एवं हि वैहायसीं वाणी वाणीमेन मशिश्रवश्रुतिसुखां कुर्वंस्तपः प्रेरणाम् कोऽसौ माम् अवदत् पुमानिति जला पूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीक्षितम दिक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थम् उत्पश्यता दिव्यं वश्च सहस्रमात तपसा तेन त्वमाराधितः तस्मै तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शो शोकक्रोध साध्व समुखाः भवास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजाः हरिमणिश्यामा वदा तत्विषः नानाभूषणरत्न दीपितदिशः राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदाः दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलं वैकुण्ठरूपं जयेत् नानादिव्य वधूजनैरभिवृताः
विद्युल्लता तुल्यया विश्वोन्मादन हृद्यगात्रलतया विद्योतिता शान्तरा तत्पादाम्बुज सौरभैककुतुका लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवम् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्ना रत्नासनाध्यासितं भासत्कोटिलसत्किरीटकटकाद्या कल्पदीप्ता कृति श्रीवत्साङ्कितमातकौस्तुभमणिच्छायारुणं विश्वेशान्तव रूपमैक्षत विधिः तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् सृष्टिस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भृत सम् दृष्ट्वा सम्भृत सम्भ्रमः कमलभूः त्वत्पादपाथोरुहे हर्ष हर्षावेशवंशवदो निपतितः हर्षावेशवंश वं व- वशं वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो जानन् तदा पादय द्वैताद्वैतभवत्स्वरूप परिमित्या तन्त्वां भजे आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिः बन्धोऽपि सञ्जायते इत्याभाष गिरं प्रतोष्य नितरां तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन् उल्लासयोल्लाघताम् ओमिति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्तत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुः अतोऽस्य रात्रिम् अस्मादृशां पुनरहः मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषां तु प्रबोधन समास्ति तदापि सृष्टिः पञ्चाशदर्धमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरेण च भवत्पिलोस् विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामः त्वयि सन्निलिल्ये जगन्ति जगन्ति च तज्जठरं समीयुः तदेदमे कार्णवमास विश्वम् तवैव वेशे फणिराजशेषे जलैकशेषे भुवने श्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताकिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिं व्रजेन तत्राखिल जीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाक्षशक्तिः प्रथमप्रबुधा प्रबोधयत् त्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तः
स्थितेषु विश्वेषु ददाथ दृष्टिम् ततस्त्वदीयादयिनाभिरन्ध्रात् उदञ्चितम् किञ्चन दिव्यपद्मम् निलीन निःशेष पदार्थमाला संक्षेपरूपम् मुकुलायमानम् तदेतदम्भोरुह कुड्मलन्ते कलेबरात्तोयपथे प्ररूढम् बहिर्निरीतम् परितस्फुरद्भिः स्वधामभेद्वान्तमलन्यकृन्तत् सम्फुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्भैजन्माभिधिराविरासीत् स्वयं प्रबुद्धाखिल वेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालय वासविष्णु ओमिति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ नवमं दशकं जगत्सृष्टिप्रकारवर्णनम् ऋतश्च कमलोद्भवः तव हि नाभिपङ्केरुहे कुतस्त्विदमम्बुधौ उदितमित्यनालोकयन् तदीक्षण कुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम् महार्णव विघूर्णितं कमलमेव तत्केवलम् विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजम् समजनीति चिन्तामगातमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्वकृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधि समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैः दृढसमाधिबन्धोलसत् प्रबोध विशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा यचष्ट परितुष्टधीः भुजगभोगभागाश्रयम् किरीटमुकुटोल्लसत् कटकहार केयूरयुग मणिस्फुरितमेखलम् सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभम् गलतलो गलतलोल्लसत्कौस्तुभम् वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रचुर वैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दृष्ट्या दिशो दृशोः कुरुष्व धियमाशु मे भुवन निर्मितो कर्मठाम् इति द्रुहिण वर्णित स्वगुण बंहिमा पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाण मदनुग्रहम् कुरु तपश्च भूयो विधे भवत्वखिल साधनी मयि च भक्तिरत्युत्कटे उदीर्य गिरमादधाः मुदितचेतसंवेधसम् शतं कृत तपास्ततः स खलु दिव्य संवत्सरान् अवाप्य च तपोबलम् मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितम् उदीक्ष्य किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपाथसी पीतवान् तवेव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजा तथाविध कृपाभरः गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि माम् गुरुतयोक्षितैरीक्षितैः ओमिति श्रीमन्नारायणीये
जगत्सृष्टिप्रकारवर्णनं नाम नवमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं दशमं दशकं सृष्टिवैविध्यवर्णनम्। वैकुण्ठवर्धित बलोऽथ भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान्। स्थास्नूनि भूर्हमयानि तथा तिरश्चाम् जातेर्मनुष्यनिवहानपि देवभेदान्। मिथ्याग्रहास्मि मतिराग विकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सदृष्ट्वा उद्दामतामसपदार्थ विधानदूनः तेने तदीयचरणस्मरणं विशुद्ध्यै। तावत् ससर्ज मनसा सनकं सनन्दं भूय सनातनमुनिं च सनत्कुमारम्। ते सृष्टिकर्मणि तु तेन नियुज्यमानाः तत्पादभक्तिरसिकाः जगुहुर्नवाणीम्। तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनि मृडो भवेकदेशः। नामानि मे कुरुत्पदानि च नामानि ते कुरुपदानि चः विरिञ्चेति आदौ रुरोद किल तेन स रुद्रनाम। एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावान्ति दत्त च पदानि भवत्पुरान् प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम्। रुद्राभिसृष्ट भयदाकृति रुद्रसङ्घ सम्पूर्यमाण भुवनत्रय भीतचेताः मा प्रजासृज तपश्चर मङ्गलायेति आचष्टन्तं कमलभूः भवदीरितात्मा। तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षो श्रीनारदश्च भगवन् भवदङ्घ्रिदासः। धर्मादिकान् अभिसृजन्नथ कर्दमं च वाणिर्विधाय निधिरङ्गज सङ्कुलोऽभूत्। तद्बोधितैः सनक दक्ष मुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन्। वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजानन गणाच्चतुराननोऽसौ। पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत्। जानन्नुपायमथ देहमजो विभज्य ते पुंसभावमभजन् मनु तद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयन् स्वम् गोविन्दमारुतपुरेश निरुन्धिरोगान्। ओमिति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् एकादशं दशकम् सनकादीनां वैकुण्ठ प्रवेशवर्णनम्। जय विजय शापवर्णनम्। हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनम् च। क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश। मनोज्ञनैः श्रेयसः काननाद्यैः अनेकवापी मणिमन्दिरै च अनोपमन्तं भवतो निकेतं मुनीश्वराः परा पुरतीतकक्ष्याः भवद्दिदृक्षून् भवनं विवुक्षून् भास्तौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन्। वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तो भवदाशयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान्। तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरान् सार्पितचारुबाहुः आनन्दयंस्तान्नभिराममूर्त्या प्रसाद्य गीर्भिस्तुतो मुनीन्द्रान् अनन्यनाथावथ पाशदौ तौ संरम्भयोगेन भवैस्त्रिभिर्त्रिभिर्माम्
उपेतमित्यात्र कृतन्यगाधीः तदीयभृत्यावथ काश्यपातौ सुरारिवीरा उदितौ द्वौ सन्ध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नात्तमशेषलोकम् मृषान्यरुन्धान् निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय ननवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार गर्वात् विनतन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्रामगवेशयं स्वां भक्तैकदृश्यः स कृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश ओमिति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं द्वादशं दशकम् वराहवतारवर्णनं भूम्युद्धारणवर्णनं च भूम्युद्धरणवर्णनं च स्वायम्भुवो मनरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्न स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितः मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगं व्यचिन्तेत् आहा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत् इत्थं त्वदङ्घ्रियुगलं शरणं यतोऽस्य नासापुटात् समभवर्षिशुकोलरूपी अङ्गुष्टमात्रवपुः उत्पतितः पुरस्तात् भूयोत कुम्भिसदृशः समजृम्भ तास्त्वम् अभ्रे तथा विधिमुदीक्ष्य अभ्रे तथा विद अभ्रे अभ्रे तथा विधमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगात् सह सूनुभिः स्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासा पुटात् किमु भवेत् तज्जितस्य माया एतां विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगगर्जित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयः नुवर्भवन्तम् तत्स्तोत्र हर्षुलमनाः परिणध्य भूयः तोयाशयां विपुलमूर्तिः अवतारस अव अव अवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षित वालधीर वालधिरवाङ्गमुखघोरघोणः तूर्णा प्रदीर्ण जलतः परिघूर्ण दक्षिणा स्तोतॄन् शिशरयन् अवतेरिथत्वम् अन्तर्जलन् तदन सङ्कुल नक्रचक्रम् भ्राम्यत्तिमिङ्गलकुलम् कलुषोर्मिमालम् आविश्य भीषणरवेन रसातलास्थान् आकम्पयन् वसुमतीम् अगवेशयस्त्वम् दृष्ट्वा तदैत्य हतकेन रसातलान्ते संवेशितान् झटिति कूटकिटीर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् तं शाङ्कुरेण वसुधा मधुधा सलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्न मुस्ताङ्कुशाङ्कित मुस्ताङ्कुराङ्कित इवाधिक पीवरात्मा उद्धूत घोर सलिलात् जलधेरुदञ्चन् क्रीडावराह वपुरीश्वर पाहि रोगात् ओमिति श्रीमन्नारायणीये वराहवतारवर्णनं भूमियुद्धरणवर्णनं चेति द्वादशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं त्रयोदशं दशकम्
हिरण्याक्षो हिरण्याक्षयुधवर्णनम्। हिरण्याक्षं तावत् वरदभवदन्वेषण परम् चरन्तं सांवर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीः नारदमुनिः शनैरोचे नन्दन् दनुजमपि निन्दं स्तव बलम् समाया समायावी विष्णुः हरति भवदीयां वसुमतीम् प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ इति स मुनिना दर्शित ततः पथः क्वासौ इति स मुनिना दर्शितपथः भवन्तं सम्प्रापद् धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतम् अवज्ञाय भगवन् महीं दृष्ट्वा दंशा शिरसि चकितां स्वेन महसा पयोधौ आधाय प्रसभमुदयुङ्क्था मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगतः नियुद्धेन क्रीडन् घटघटरवोद्घुष्टव्यता रणालोकोत्सुक्यान् मिलति सुरसङ्घे धृतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिन् तव खलु गदायां दितिभुवः गदाघातात् भूमौ झटिति पतितायां महः भोः मृदुस्मेरास्यस्त्वं दनुजकुलनिर्मूलनचणम् महाचक्रं स्मृत्वा करभुवि दधानोरुचिषे ततः शूलङ्कालप्रतिमऋषि दयिते विसृजति त्वयि चिन्धत्येन करकलितचक्रप्रहरणात् समारुष्टौ मुष्ट्या सकलो विधुतं स्वां समतनोत् कलन्माये मायाः त्वयि किल जगन्मोहनकरीः भवच्चक्र भवच्चक्रज्योतिष्कनलवनिपातेन विधुते ततो माया चक्रे वितदघनरोषान्धमनसम् घरिष्ठाभिर्मुष्टिः घरिष्ठाभिर्मुष्टिप्रहृतिभिः अभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपादप्रमथितः गलद्रक्तो वक्त्रात् अपतत् ऋषिभिः श्लाघितहतिः तदा तदा त्वामुद्दाम प्रमथभर विद्योतिहृदयाः मुनीन्द्रासान्द्राभिः स्तुतिभिरनुवन्नध्वरतनूम् तचिच्छन्दो रोमस्वपि कुशगणः चक्षुषि घृतम् चतुर्होतोरुघ्रौ सुगपि वदने चोदर इडा यः जिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगल देशाप्युपसदः देशाप्युपसदः मुनीन्द्रैरित्यादि स्तवनमुखैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते ओमिति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ओम अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृत समनुस्मृत तावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्म निजमन्तर मन्तराय हीनं चरितं ते कथयन् सुखन्निनाय समये खलु तत्र कर्धमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यम् भगवंस्त्वामयुतं समास्तिषेवे गरुडोपरि कालमेघकं मेघकम्रम्
विलसत्केलि सरोज पाणिपद्मम् हसितोल्लसिता हसितोल्लसिताननौ विभो त्वम् वपुराविष्कुरुषे स्वगर्दमाय स्तुवते पुलकाव्रताय तस्मै मनुपुत्रीन्द्रयितान् न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महि समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवतीरितनारदोपदिष्टः समगात् कर्दमम् कर्दममागतिप्रतीक्षम् मनुनोपहृताञ्च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निवृत्तोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासन प्रभावात् दयिता कामकृते कृते विमाने वनिता कुलसङ्कुलो नवात्मा व्यह व्यहरद्देव पथेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत् तज्जननोत्सुको न्यवात्सीत् निजभर्तृगिरा भवन्निषेव निरा निरतायमथ देवदेवहूत्यां कपिलस्त्वामज कपिलस्त्वमजा यथा जना निज भर्तृगिरा भवन् निषेवा निरताय मथ देव देवहूत्यां कपिलास्त्वं मजा यथा जनानां कथयिष्यन् परमात्म तत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्ये कपिलात्मक वायुमन्दिरेश परितं त्वं परिपाहि मां गदौघात्। ओमिति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं पञ्चदशं दशकम् कपिलोपदेशः। मतिरिह गुणसक्ता बन्धकृतेष्वसक्ता त्वमृतकृतपरुन्धे भक्तियोगास्तु सक्तिम् महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरुति त्वं देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूयानि अपि हृदपि दशाक्षी पुरुषः पञ्चविंशः इति विदित विभो विभागो मुच्यते सौ प्रकृत्याः कपिलतनुरुति त्वं देवहूत्यै न्यगादीः गुणोद्यैः नाज्यते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरुति त्वं देवहूत्यै न्यगादीः विमलमतिरुपातैः आसनाद्यैर्मदङ्गम् गरुडसमधिरूढं दिव्यभूषायुधाङ्कम् रुचितुलिततमालं शीलये तानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः मम गुणगणालि मम गुणगण मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरी दोघ प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बम् प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गुहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः युवति झठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्यति येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाध्वोपगामी
मयि विहितमक मयि विहितमकामं कर्म तुदः प्रथाथम् कपिलतनुरिते त्वं देवहूत्यै नगाधीः इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य पङ्गतो योगी सङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्यां परमतिमुपहूत्य तत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूय आमयान्मे गुरुपवनपुरेश त्वय्युपाधत्स्वभक्तिम् ओमिति श्रीमन्नारायणीये कपिलोपदेशनाम पञ्च कपिलोपदेशं नाम पञ्चदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ॐ श्री हरये नमः।